प्यारे भक्तों, संकट मोचन हनुमान सभी प्रकार के संकटों को हरने के लिए जाने जाते हैं। यदि हनुमान जी को कोई व्यक्ति अपनी भक्ति द्वारा प्रसन्न कर देता है तो उसके जीवन के भाग्य खुल जाते हैं। बीमारी, धन की कमी, व्यापार में घाटा, कर्जे में डूब जाना एवं घर में कलेश का रहना, यह सभी प्रकार के दुख संकट मोचन हनुमान अपने साथ सदा के लिए ले जाते हैं। और आज हम आपको हनुमान जी को शीघ्र अति शीघ्र प्रसन्न करने वाला एक ऐसा मंत्र देने वाले हैं जो बेहद छोटा है, परंतु इसका चमत्कार आपके जीवन की सभी परेशानियों को सदा के लिए मिटा देगा। यह मंत्र आपको केवल 108 बार जाप करना है। जब आप इस मंत्र का 108 बार जप करेंगे तब आपको स्वयं पहले दिन से ही असर दिखने लगेगा। इस मंत्र का जाप करने के लिए आपको किसी विशेष स्थान की आवश्यकता नहीं है, बस आपको पूर्ण श्रद्धा के साथ इस मंत्र का जाप करना है। किंतु यदि आपको लगता है कि आप इस मंत्र का जाप करने में असमर्थ हैं तो आप इस मंत्र को अपने मोबाइल पर भी सुन सकते हैं, लेकिन इस बात का विशेष ध्यान रखना कि इस मंत्र को बीच में मत छोड़ना, अन्यथा इसका लाभ आपको प्राप्त नहीं हो पाएगा। तो चलिए मंत्र की शुरुआत करते हैं। संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्, नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्, नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्, नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्, नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्, नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्, नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्, नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्, नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्, नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्, नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्, नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्, नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्, नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्, नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्, नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्, नकारात्मका न आयान्तु
बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां
मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु
बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत् भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत् भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत् भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत् भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत् भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत् भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत् भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत् भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत् भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत् भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत् भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत् भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत् भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत् भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत् भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत् भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत् भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत् भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत् भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत् भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत् भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां
मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु
बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां
मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु
बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत् भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत् भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत् भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत् भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत् भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत् भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत् भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत् भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत् भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत् भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत् भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत् भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत् भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत् भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत् भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत् भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत् भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत् भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत् भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत् भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत् भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। सङ्कटानि सर्वाणि त्वां
मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु
बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान्। नकारात्मका न आयान्तु बद्धान् रक्ष त्वमेव न। सङ्कटानि सर्वाणि त्वां
मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्षत्वमेव न। संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु
बद्धान् रक्ष्त्वमेव न। संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्ष्त्वमेव न। संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्ष्त्वमेव न। संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्ष्त्वमेव न। संकटानि सर्वाणि त्वां मोचयन्तु हनुमत भगवान् नकारात्मका न आयान्तु बद्धान् रक्ष्त्वमेव न।